श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 36 सर्गः। मारीच श्रूयतां तात वचनं मम भाषतः आर्तोऽस्मि मम चार्तस्य भवान् हि परमागतिः। जानीषे त्वं जनस्थाने यथा भ्राता खरो मम दूषणश्च महाबाहुः स्वसा शूर्पणखा च मे। त्रिशिराश्च महातेजाः राक्षसः पिशिताशनः अन्ये च बहवः शूराः लब्धलक्षा निशाचराः वसन्ति मन्नियोगेन रतिवासञ्च राक्षसाः बाधमाना महारण्ये मुनीन् वै धर्मचारिणः। 14 रक्षसां भीमकर्मणां शूराणां लब्धलक्षाणां खरचित्तानुवर्तिनाम्। ते त्विदानीं जनस्थाने वसमाना महाबलाः संगताः परमायत्ताः रामेण सह संयुगे नानाप्रहरणोपेताः खरप्रमुखराक्षसाः। तेन सञ्जातरोषेण रामेण रणमूर्धनि अनुक्त्वा परुषं किञ्चित् शरैः व्यापारितं धनुः। 14 रक्षसामुग्रतेजसां निहतानि शरैस्तीक्ष्णैः मानुषेण पदातिना। खरश्च निहतः संख्ये दूषणश्च निपातितः हतश्च त्रिशिराश्चापि निर्भया दण्डकाकृताः। पित्रा निरस्तः क्रुद्धेन सभार्यः क्षीणजीवितः सहन्ता तस्य सैन्यस्य रामः क्षत्रियपांसनः। दुःशीलः कर्कशः तीक्ष्णः मूर्खः लुब्धः अजितेन्द्रियः त्यक्तधर्मः ह्यधर्मात्मा भूतानामहिते रतः। येन वैरं विनारण्ये सत्वमाश्रित्य केवलं कर्णनासापहरणात् भगिनी मे विरूपिता। तस्य भार्यां जनस्थानात् सीतां सुरसुतोपमाम् आनयिष्यामि विक्रम्य सहायस्तत्र मे भव। त्वया ह्यहं सहायेन पार्श्वस्थेन महाबल भ्रातृभिश्च सुरान् युद्धे समग्रान्नाभिचिन्तये। तत्सहायो भवत्वं मे समर्थो ह्यसि राक्षसा
वीर्ये युद्धे च दर्पे च न ह्यस्ति सदृशस्तव उपायज्ञो महान् शूरः सर्वमायाविशारदः एतदर्थमिह प्राप्तः त्वत्समीपं निशाचरा शृणु तत्कर्म साहाय्ये यत्कार्यं वचनान्मम सौवर्णस्त्वं मृगो भूत्वा चित्रो रजतबिन्दुभिः आश्रमे तस्य रामस्य सीतायाः प्रमुखे चरा त्वां तु निस्संशयं सीता दृष्ट्वा तु मृगरूपिणं गृह्यतामिति भर्तारं लक्ष्मणं चाभिधास्यति ततस्तयोरपाये तु शून्ये सीतां यथा सुखम् निराबाधो हरिष्यामि राहुश्चन्द्रप्रभामिव ततः पश्चात् सुखं रामे भार्याहरणकर्षिते विश्रब्धं प्रहरिष्यामि कृतार्थेनान्तरात्मना तस्य रामकथां श्रुत्वा मारीचस्य महात्मनः शुष्कं समभवद्वक्त्रं परितप्तो बभूवः ओष्ठौ परिलिहन् शुष्कौ नेत्रैरनिमिषैरिव मृतभूत इवार्तस्तो रावणं समुदैक्षता स रावणं त्रस्तविषण्णचेताः महावने रामपराक्रमज्ञः कृताञ्जलिः तत्त्वमुवाच वाक्यं हितं च तस्मै हितमात्मनश्च इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 36 सर्गः।